शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परस्यतम् विघ्नम् निघ्नन्ति सततम् विश्वक्सेनम् तमाश्रये। శ్రీ గురుభ్యో నమః. శ్రీ లక్ష్మీ అష్టోత్తర శతనామ స్తోత్రం. దేవ్యువాచ దేవదేవ మహాదేవ త్రికాలజ్ఞ మహేశ్వర కరుణాకర దేవేశ భక్తానుగ్రహకారక అష్టోత్తర శతం లక్ష్మా శ్రోతుమిచ్ఛామి తత్వతః. ఈశ్వర ఉవాచ దేవీ సాధు మహాభాగే మహాభాగ్యప్రదాయకం సర్వైశ్వర్యకరం పుణ్యం సర్వపాపప్రణాశనం సర్వదారిద్ర్యశమనం శ్రవణాద్భుక్తిముక్తిదం రాజవస్యకరం దివ్యం గుహ్యాద్గుహ్యతరం పరం దుర్లభం సర్వదేవానాం చతుషష్టికళాస్పదం పద్మాదీనాం వరాంతానాం నిధీనాం నిత్యదాయకం సమస్తదేవ సంసేవ్యం అణిమాద్యష్టసిద్ధిదం కిమత్ర బహునోక్తేన దేవీ ప్రత్యక్షదాయకం. తవ ప్రీత్యాద్య వక్ష్యామి సమాహితమనఃశృణు అష్టోత్తరశతస్యాస్య మహాలక్ష్మీస్తు దేవత క్లీం బీజపదమిత్యుక్తం శక్తిస్తు భువనేశ్వరీ అంగన్యాసః కరన్యాసః సైత్యాది ప్రకీర్తితః. ధ్యానం. వందే పద్మకరాం ప్రసన్నవదనాం సౌభాగ్యదాం భాగ్యదాం హస్తాభ్యామభయప్రదాం మణిగణైర్నానావిధైర్భూషితాం భక్తాభీష్టఫలప్రదాం హరిహరబ్రహ్మాదిభిः సేవితాం పార్శ్వే పంకజశంఖపద్మనిధిభిः యుక్తాం సదాశక్తిభిः సరసిజనయనే సరోజహస్తే ధవళతరాం సుఖగంధమాల్యశోభే భగవతీ హరివల్లభే మనోజ్ఞే త్రిభువనభూతికరి ప్రసీద మహ్యం. ఓం ప్రకృతిం వికృతిం విద్యాం సర్వభూతహితప్రదాం శ్రద్ధాం విభూతిం సురభిం నమామి పరమాత్మికాం వాచం పద్మాలయాం పద్మాం శుచిం స్వాహాం స్వధాం సుధాం ధన్యాం హిరణ్మయీం లక్ష్మీం నిత్యపుష్టాం విభావరీం అదితిం చ దితిం దీప్తాం వసుధాం వసుధారిణీం నమామి కమలాం కాంతాం కామాక్షీం క్రోధసంభవాం అనుగ్రహప్రదాం బుద్ధిం అనఘాం హరివల్లభాం అశోకామృతాం దీప్తాం లోకశోకవినాశినీం నమామి ధర్మనిలయాం కరుణాం లోకమాతరం పద్మప్రియాం పద్మహస్తాం పద్మాక్షీం పద్మసుందరీం పద్మోద్భవాం పద్మముఖీం పద్మనాభప్రియాం రమాం పద్మమాలాధరాం దేవీం పద్మినీం పద్మగంధినీం పుణ్యగంధాం సుప్రసన్నాం ప్రసాదాభిముఖీం ప్రభాం నమామి చంద్రవదనాం చంద్రాం చంద్రసహోదరీం చతుర్భుజాం చంద్రరూపామిందిరామిందుశీతలాం ఆహ్లాదజననీం పుష్టిం శివాం శివకరీం సతీం విమలాం విశ్వజననీం తుష్టిం దారిద్ర్యనాశినీం ప్రీతిపుష్కరిణీం శాంతాం శుక్లమాల్యాంబరాం శ్రియం భాస్కరీం బిల్వనిలయాం వరారోహాం యశస్వినీం వసుంధరాముదారాంగాం హరిణీం హేమమాలినీం ధనధాన్యకరీం సిద్ధిం స్త్రైణ సౌమ్యాం శుభప్రదాం నృపవేస్మగతానందాం వరలక్ష్మీం వసుప్రదాం శుభాం హిరణ్యప్రాకారాం సముద్రతనయాం జయాం. नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थिताम्। विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रिताम्। दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीम्। नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकाम्। त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीम्। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीम्। दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम्। श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधराम्। त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्। मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः। क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम्। अदितिं च दितिं दीप्तां वसुधां वसुधारिणीम्। नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम्। अनुग्रहप्रदां बुद्धिम् अनघां हरिवल्लभाम्। अशोकामृतां दीप्तां लोकशोकविनाशिनीम्। नमामि धर्मनिलयां करुणां लोकमातरम्। पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीम्। पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमाम्। पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीम्। पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभाम्। नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीम्। चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम्। आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीम्। विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीम्। प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियम्। भास्करीं बिल्वनिलयां वरारोहां यशस्विनीम्। वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीम्। धनधान्यकरीं सिद्धिं स्त्रैणसौम्यां शुभप्रदाम्। नृपवेश्मगतानन्दां वरलक्ष्मीं वसुप्रदाम्। शुभां हिरण्यप्राकारां समुद्रतनयां जयाम्। नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थिताम्। विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रिताम्। दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीम्। नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकाम्। त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीम्। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीम्। दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम्। श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधराम्। त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्। मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः। क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम्। अदितिं च दितिं दीप्तां वसुधां वसुधारिणीम्। नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम्। अनुग्रहप्रदां बुद्धिम् अनघां हरिवल्लभाम्। अशोकामृतां दीप्तां लोकशोकविनाशिनीम्। नमामि धर्मनिलयां करुणां लोकमातरम्। पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीम्। पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमाम्। पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीम्। पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभाम्। नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीम्। चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम्। आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीम्। विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीम्। प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियम्। भास्करीं बिल्वनिलयां वरारोहां यशस्विनीम्। वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीम्। धनधान्यकरीं सिद्धिं स्त्रैणसौम्यां शुभप्रदाम्। रूपवेश्मगतानन्दां वरलक्ष्मीं वसुप्रदाम्। शुभां हिरण्यप्राकारां समुद्रतनयां जयाम्। नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थिताम्। विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रिताम्। दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीम्। नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकाम्। त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीम्। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीम्। दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम्। श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधराम्। त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्। मातर्नमामि कमले कमलायताक्षी। श्रीविष्णुहृत्कमलवासिनि विश्वमातः। क्षीरोदजे कमलकोमलगर्भगौरी। लक्ष्मी प्रसीद सततं नमतां शरण्ये। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां। श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधाम्। धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम्। अदितिं च दितिं दीप्तां वसुधां वसुधारिणीम्। नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम्। अनुग्रहप्रदां बुद्धिम् अनघां हरिवल्लभाम्। अशोकामृतां दीप्तां लोकशोकविनाशिनीम्। नमामि धर्मनिलयां करुणां लोकमातरम्। पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीम्। पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमाम्। पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीम्। पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभाम्। नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीम्। चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम्। आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीम्। विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीम्। प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियम्। भास्करीं बिल्वनिलयां वरारोहां यशस्विनीम्। वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीम्। धनधान्यकरीं सिद्धिं स्त्रैणसौम्यां शुभप्रदाम्। नृपवेस्मगतानन्दां वरलक्ष्मीं वसुप्रदाम् शुभां हिरण्यप्राकारां समुद्रतनयां जयाम् नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थिताम् विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रिताम् दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीम् नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकाम् त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीम् लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीम् दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधराम् त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्। मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् आदितिं च दितिं दीप्तां वसुधां वसुधारिणीम् नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम् अनुग्रहप्रदां बुद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीम् नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीम् पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैणसौम्यां शुभप्रदां नृपवेस्मगतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रिताम् दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकाम् त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीम् लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्। मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां। धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं च दितिं दीप्तां वसुधां वसुधारिणीम् नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम् अनुग्रहप्रदां बुद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीम् नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीम् पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमाम् पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीम् पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभाम् नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीम् चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैणसौम्यां शुभप्रदां रूपवेश्मगतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयाम् नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीम् लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम् वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम् अनुग्रहप्रदां बुद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभाम् नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैण सौम्यां शुभप्रदाम् रूपवेस्मगतानन्दां वरलक्ष्मीं वसुप्रदाम् शुभां हिरण्यप्राकारां समुद्रतनयां जयाम् नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थिताम् विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रिताम् दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीम् नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकाम् त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीम् लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीम् दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधराम् त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्। मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः। क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् आदितिं च दितिं दीप्तां वसुधां वसुधारिणीम् नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम् अनुग्रहप्रदां बुद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीम् नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीम् पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैण सौम्यां शुभप्रदाम् रूपवेस्मगतानन्दां वरलक्ष्मीं वसुप्रदाम् शुभां हिरण्यप्राकारां समुद्रतनयां जयाम् नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थिताम् विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रिताम् दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकाम् त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीम् लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्। मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः। क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं च दितिं दीप्तां वसुधां वसुधारिणीम् नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम् अनुग्रहप्रदां बुद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीम् नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीम् पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमाम् पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीम् पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभाम् नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीम् चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैणसौम्यां शुभप्रदाम् रूपवेश्मगतानन्दां वरलक्ष्मीं वसुप्रदाम् शुभां हिरण्यप्राकारां समुद्रतनयां जयाम् नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थिताम् विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रिताम् दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकाम् त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधराम् त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम् वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं च दितिं दीप्तां वसुधां वसुधारिणीम् नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम् अनुग्रहप्रदां बुद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीम् नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीम् पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमाम् पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीम् पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभाम् नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीम् चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं। वसुन्धरामुदाराङ्गाम् हरिणीम् हेममालिनीम् धनधान्यकरीम् सिद्धिं स्त्रैण सौम्याम् शुभप्रदाम् रूपवेस्मगतानन्दाम् वरलक्ष्मीम् वसुप्रदाम् शुभाम् हिरण्यप्राकाराम् समुद्रतनयाम् जयाम् नमामि मङ्गलाम् देवीम् विष्णुवक्षस्थलस्थिताम् विष्णुपत्नीम् प्रसन्नाक्षीम् नारायणसमाश्रिताम् दारिद्र्यध्वंसिनीम् देवीम् सर्वोपद्रववारिणीम् नवदुर्गाम् महाकाळीम् ब्रह्मविष्णुशिवात्मिकाम् त्रिकालज्ञानसम्पन्नाम् नमामि भुवनेश्वरीम् लक्ष्मीम् क्षीरसमुद्रराजतनयाम् श्रीरङ्गधामेश्वरीम् दासीभूतसमस्तदेववनिताम् लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधराम् त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम्। मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् आदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम् अनुग्रहप्रदां बुद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैण सौम्यां शुभप्रदां रूपवेस्मगतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकाळीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्। मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम्। आदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम्। अनुग्रहप्रदां बुद्धिम् अनघां हरिवल्लभाम्। अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरम्। पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम्। आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैणसौम्यां शुभप्रदां रूपवेश्मगतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः। क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम्। आदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम्। अनुग्रहप्रदां बुद्धिम् अनघां हरिवल्लभाम्। अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरम्। पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम्। आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं। भास्करीं बिल्वनिलयां वरारोहां यशस्विनीम् वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीम् धनधान्यकरीं सिद्धिं स्त्रैण सौम्यां शुभप्रदाम् रूपवेस्मगतानन्दां वरलक्ष्मीं वसुप्रदाम् शुभां हिरण्यप्राकारां समुद्रतनयां जयाम् नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थिताम् विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रिताम् दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीम् नवदुर्गां महाकाळीं ब्रह्मविष्णुशिवात्मिकाम् त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीम् लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीम् दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधराम् त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्। मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् आदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम् अनुग्रहप्रदां बुद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैण सौम्यां शुभप्रदां रूपवेस्मगतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकाळीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्। मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। ॐ। प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदाम् श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधाम् धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं च दितिं दीप्तां वसुधां वसुधारिणीम् नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम् अनुग्रहप्रदां बुद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीम् नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीम् पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमाम् पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीम् पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभाम् नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीम् चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीम् विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीम् प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियम् भास्करीं बिल्वनिलयां वरारोहां यशस्विनीम् वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीम् धनधान्यकरीं सिद्धिं स्त्रैणसौम्यां शुभप्रदाम् रूपवेश्मगतानन्दां वरलक्ष्मीं वसुप्रदाम् शुभां हिरण्यप्राकारां समुद्रतनयां जयाम् नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थिताम् विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रिताम् दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीम् नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकाम् त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीम् लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीम् दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधराम् त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्। मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधाम् धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं च दितिं दीप्तां वसुधां वसुधारिणीम् नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम् अनुग्रहप्रदां बुद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीम् नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीम् पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमाम् पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीम् पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभाम् नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीम् चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीम् विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीम्। प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियम् भास्करीं बिल्वनिलयां वरारोहां यशस्विनीम् वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीम् धनधान्यकरीं सिद्धिं स्त्रैणसौम्यां शुभप्रदाम् रूपवेस्मगतानन्दां वरलक्ष्मीं वसुप्रदाम् शुभां हिरण्यप्राकारां समुद्रतनयां जयाम् नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थिताम् विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रिताम् दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकाम् त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीम् लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीम् दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधराम् त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्। मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। त्रिकालं यो जपेद्विद्वान् षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोत्ययत्नतः। देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतम् येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः। भृगुवारे शतं धीमान् पठेत्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेरैव भूतले। दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं शतम् येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः। भुक्त्वा तु विपुलान् भोगान् अन्ते सायुज्यमाप्नुयात्। प्रातःकाले पठेन्नित्यं सर्वदुःखोपशान्तये। पठं तु चिन्तयेद्देवीं सर्वाभरणभूषिताम्। इति श्रीमहालक्ष्मी अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। శ్రీ లక్ష్మీ సహస్రనామావళి. ఓం శ్రీం నిత్యగతాయై నమః. ఓం శ్రీం అనంతనిత్యాయై నమః. ఓం శ్రీం నందిన్యై నమః. ఓం శ్రీం జనరంజన్యై నమః. ఓం శ్రీం నిత్యప్రకాశిన్యై నమః. ఓం శ్రీం స్వప్రకాశస్వరూపిణ్యై నమః. ఓం శ్రీం మహాలక్ష్మ్యై నమః. ఓం శ్రీం మహాకాళ్యై నమః. ఓం శ్రీం మహాకన్యాయై నమః. ఓం శ్రీం సరస్వత్యై నమః. ఓం శ్రీం భోగవైభవసంధాత్ర్యై నమః. ఓం శ్రీం భక్తానుగ్రహకారిణ్యై నమః. ఓం శ్రీం ఈశావాస్యాయై నమః. ఓం శ్రీం మహామాయాయై నమః. ఓం శ్రీం మహాదేవ్యై నమః. ఓం శ్రీం మహేశ్వర్యై నమః. ఓం శ్రీం హృల్లేఖాయై నమః. ఓం శ్రీం పరమాయై నమః. ఓం శ్రీం శక్తయే నమః. ఓం శ్రీం మాతృకాబీజరూపిణ్యై నమః. ఓం శ్రీం నిత్యానందాయై నమః. ఓం శ్రీం నిత్యబోధాయై నమః. ఓం శ్రీం నాదిన్యై నమః. ఓం శ్రీం జనమోదిన్యై నమః. ఓం శ్రీం సత్యవ్రత్యయిన్యై నమః. ఓం శ్రీం స్వప్రకాశాత్మరూపిణ్యై నమః. ఓం శ్రీం త్రిపురాయై నమః. ఓం శ్రీం భైరవ్యై నమః. ఓం శ్రీం విద్యాయై నమః. ఓం శ్రీం హంసాయై నమః. ॐ श्रीं वागीश्वर्यै नमः। ॐ श्रीं शिवायै नमः। ॐ श्रीं वाग्देव्यै नमः। ॐ श्रीं महारात्र्यै नमः। ॐ श्रीं कालरात्र्यै नमः। ॐ श्रीं त्रिलोचनायै नमः। ॐ श्रीं भद्रकाल्यै नमः। ॐ श्रीं कराल्यै नमः। ॐ श्रीं महाकाल्यै नमः। ॐ श्रीं तिलोत्तमायै नमः। ॐ श्रीं काल्यै नमः। ॐ श्रीं कराळवक्त्रान्तायै नमः। ॐ श्रीं कामाक्षै नमः। ॐ श्रीं कामदायै नमः। ॐ श्रीं शुभायै नमः। ॐ श्रीं चण्डिकायै नमः। ॐ श्रीं चण्डरूपेशायै नमः। ॐ श्रीं चामुण्डायै नमः। ॐ श्रीं चक्रधारिण्यै नमः। ॐ श्रीं त्रैलोक्यजनन्यै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं त्रैलोक्यविजयोत्तमायै नमः। ॐ श्रीं सिद्धलक्ष्म्यै नमः। ॐ श्रीं क्रियालक्ष्म्यै नमः। ॐ श्रीं मोक्षलक्ष्म्यै नमः। ॐ श्रीं प्रसादिन्यै नमः। ॐ श्रीं उमायै नमः। ॐ श्रीं भगवत्यै नमः। ॐ श्रीं दुर्गायै नमः। ॐ श्रीं चान्द्रै नमः। ॐ श्रीं दाक्षायण्यै नमः। ॐ श्रीं प्रत्यङ्गिरायै नमः। ॐ श्रीं धरायै नमः। ॐ श्रीं वेलायै नमः। ॐ श्रीं लोकमात्रे नमः। ॐ श्रीं हरिप्रियायै नमः। ॐ श्रीं पार्वत्यै नमः। ॐ श्रीं परमायै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं ब्रह्मविद्याप्रदायिन्यै नमः। ॐ श्रीं अरूपायै नमः। ॐ श्रीं बहुरूपायै नमः। ॐ श्रीं विरूपायै नमः। ॐ श्रीं विश्वरूपिण्यै नमः। ॐ श्रीं पञ्चभूतात्मिकायै नमः। ॐ श्रीं परायै नमः। ॐ श्रीं काल्यै नमः। ॐ श्रीं मायै नमः। ॐ श्रीं पञ्चिकायै नमः। ॐ श्रीं वाङ्मय्यै नमः। ॐ श्रीं हविप्रत्यधिदेवतायै नमः। ॐ श्रीं देवमात्रे नमः। ॐ श्रीं सुरेशानायै नमः। ॐ श्रीं वेदगर्भायै नमः। ॐ श्रीं अम्बिकायै नमः। ॐ श्रीं धृत्यै नमः। ॐ श्रीं सङ्ख्यायै नमः। ॐ श्रीं जातये नमः। ॐ श्रीं क्रियाशक्त्यै नमः। ॐ श्रीं प्रकृत्यै नमः। ॐ श्रीं मोहिन्यै नमः। ॐ श्रीं मह्यै नमः। ॐ श्रीं यज्ञविद्यायै नमः। ॐ श्रीं महाविद्यायै नमः। ॐ श्रीं गुह्यविद्यायै नमः। ॐ श्रीं विभावर्यै नमः। ॐ श्रीं ज्योतिष्मत्यै नमः। ॐ श्रीं महामात्रे नमः। ॐ श्रीं सर्वमन्त्रफलप्रदायै नमः। ॐ श्रीं दारिद्र्यध्वंसिन्यै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं हृदयग्रन्थिभेदिन्यै नमः। ॐ श्रीं सहस्रादित्यसङ्कासायै नमः। ॐ श्रीं चन्द्रिकायै नमः। ॐ श्रीं चन्द्ररूपिण्यै नमः। ॐ श्रीं गायत्र्यै नमः। ॐ श्रीं सोमसम्भूत्यै नमः। ॐ श्रीं सावित्र्यै नमः। ॐ श्रीं प्रणवात्मिकायै नमः। ॐ श्रीं शाङ्कर्यै नमः। ॐ श्रीं वैष्णव्यै नमः। ॐ श्रीं ब्राह्म्यै नमः। ॐ श्रीं सर्वदेवनमस्कृतायै नमः। ॐ श्रीं सेव्यदुर्गायै नमः। ॐ श्रीं कुबेराक्ष्यै नमः। ॐ श्रीं करवीरनिवासिन्यै नमः। ॐ श्रीं जयायै नमः। ॐ श्रीं विजयायै नमः। ॐ श्रीं जयन्त्यै नमः। ॐ श्रीं अपराजितायै नमः। ॐ श्रीं कुब्जिकायै नमः। ॐ श्रीं कालिकायै नमः। ॐ श्रीं शास्त्रै नमः। ॐ श्रीं वीणापुस्तकधारिण्यै नमः। ॐ श्रीं सर्वज्ञशक्त्यै नमः। ॐ श्रीं श्रीशक्त्यै नमः। ॐ श्रीं ब्रह्मविष्णुशिवात्मिकायै नमः। ॐ श्रीं इडापिङ्गलिकामध्यमृणालीतन्तुरूपिण्यै नमः। ॐ श्रीं यज्ञेशान्त्यै नमः। ॐ श्रीं प्रधायै नमः। ॐ श्रीं दीक्षायै नमः। ॐ श्रीं दक्षिणायै नमः। ॐ श्रीं सर्वमोहिन्यै नमः। ॐ श्रीं अष्टाङ्गयोगिन्यै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं निर्बीजध्यानगोचरायै नमः। ॐ श्रीं सर्वतीर्थस्थितायै नमः। ॐ श्रीं शुद्धायै नमः। ॐ श्रीं सर्वपर्वतवासिन्यै नमः। ॐ श्रीं वेदशास्त्रप्रभायै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं षडङ्गादिपदक्रमायै नमः। ॐ श्रीं शिवायै नमः। ॐ श्रीं दात्रै नमः। ॐ श्रीं शुभानन्दायै नमः। ॐ श्रीं यज्ञकर्मस्वरूपिण्यै नमः। ॐ श्रीं व्रतिन्यै नमः। ॐ श्रीं मेनकायै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं ब्रह्माण्यै नमः। ॐ श्रीं ब्रह्मचारिण्यै नमः। ॐ श्रीं एकाक्षरपरायै नमः। ॐ श्रीं तारायै नमः। ॐ श्रीं भवबन्धविनाशिन्यै नमः। ॐ श्रीं विश्वम्भरायै नमः। ॐ श्रीं धराधारायै नमः। ॐ श्रीं निराधारायै नमः। ॐ श्रीं अधिकस्वरायै नमः। ॐ श्रीं राकायै नमः। ॐ श्रीं कुह्वे नमः। ॐ श्रीं अमावास्यायै नमः। ॐ श्रीं पूर्णिमायै नमः। ॐ श्रीं अनुमत्यै नमः। ॐ श्रीं द्युतये नमः। ॐ श्रीं सिनीवाल्यै नमः। ॐ श्रीं शिवायै नमः। ॐ श्रीं अवस्यायै नमः। ॐ श्रीं वैश्वदेव्यै नमः। ॐ श्रीं पिसङ्गिलायै नमः। ॐ श्रीं पिप्पलायै नमः। ॐ श्रीं विशालाक्षै नमः। ॐ श्रीं रक्षोघ्न्यै नमः। ॐ श्रीं वृष्टिकारिण्यै नमः। ॐ श्रीं दुष्टविद्राविण्यै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं सर्वोपद्रववारिण्यै नमः। ॐ श्रीं शारदायै नमः। ॐ श्रीं शरसन्धायै नमः। ॐ श्रीं सर्वशस्त्रस्वरूपिण्यै नमः। ॐ श्रीं युद्धमध्यस्थितायै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं सर्वभूतप्रभञ्जन्यै नमः। ॐ श्रीं अयुद्धायै नमः। ॐ श्रीं युद्धरूपायै नमः। ॐ श्रीं शान्तायै नमः। ॐ श्रीं शान्तिस्वरूपिण्यै नमः। ॐ श्रीं गङ्गायै नमः। ॐ श्रीं सरस्वती वेणी यमुना नर्मदापगायै नमः। ॐ श्रीं समुद्रवसनावासायै नमः। ॐ श्रीं ब्रह्माण्डश्रेणिमेखलायै नमः। ॐ श्रीं पञ्चवक्त्रायै नमः। ॐ श्रीं दशभुजायै नमः। ॐ श्रीं शुद्धस्फटिकसन्निभायै नमः। ॐ श्रीं रक्तायै नमः। ॐ श्रीं कृष्णायै नमः। ॐ श्रीं सीतायै नमः। ॐ श्रीं पीतायै नमः। ॐ श्रीं सर्ववर्णायै नमः। ॐ श्रीं सर्ववर्णायै नमः। ॐ श्रीं निरीश्वर्यै नमः। ॐ श्रीं कालिकायै नमः। ॐ श्रीं चक्रिकायै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं सत्यायै नमः। ॐ श्रीं वटुकास्थितायै नमः। ॐ श्रीं तरुण्यै नमः। ॐ श्रीं वारुण्यै नमः। ॐ श्रीं नार्यै नमः। ॐ श्रीं ज्येष्ठादेव्यै नमः। ॐ श्रीं सुरेश्वर्यै नमः। ॐ श्रीं विश्वम्भराधरायै नमः। ॐ श्रीं कर्त्रे नमः। ॐ श्रीं गणार्गणविभञ्जन्यै नमः। ॐ श्रीं सन्ध्यारात्रादिवाज्योत्स्नायै नमः। ॐ श्रीं कलाकाष्ठायै नमः। ॐ श्रीं निमेषिकायै नमः। ॐ श्रीं उर्व्यै नमः। ॐ श्रीं कात्यायन्यै नमः। ॐ श्रीं शुभ्रायै नमः। ॐ श्रीं संसारार्णवतारिण्यै नमः। ॐ श्रीं कपिलायै नमः। ॐ श्रीं कीलिकायै नमः। ॐ श्रीं अशोकायै नमः। ॐ श्रीं मल्लिकानवमल्लिकायै नमः। ॐ श्रीं देविकायै नमः। ॐ श्रीं नन्दिकायै नमः। ॐ श्रीं शान्तायै नमः। ॐ श्रीं भञ्जिकायै नमः। ॐ श्रीं भयभञ्जिकायै नमः। ॐ श्रीं कौशिक्यै नमः। ॐ श्रीं वैदिक्यै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं सौर्यै नमः। ॐ श्रीं रूपाधिकायै नमः। ॐ श्रीं अतिभायै नमः। ॐ श्रीं दिग्वस्त्रायै नमः। ॐ श्रीं नववस्त्रायै नमः। ॐ श्रीं कन्यकायै नमः। ॐ श्रीं कमलोद्भवायै नमः। ॐ श्रीं श्रियै नमः। ॐ श्रीं सौम्यलक्षणायै नमः। ॐ श्रीं अतीतदुर्गायै नमः। ॐ श्रीं सूत्रप्रबोधिकायै नमः। ॐ श्रीं श्रद्धायै नमः। ॐ श्रीं मेधायै नमः। ॐ श्रीं कृतये नमः। ॐ श्रीं प्रज्ञायै नमः। ॐ श्रीं धारणायै नमः। ॐ श्रीं कान्त्यै नमः। ॐ श्रीं श्रुतये नमः। ॐ श्रीं श्रुतये नमः। ॐ श्रीं धृतये नमः। ॐ श्रीं धन्यायै नमः। ॐ श्रीं भूतये नमः। ॐ श्रीं इष्ट्यै नमः। ॐ श्रीं मनीषिण्यै नमः। ॐ श्रीं विरक्तये नमः। ॐ श्रीं व्यापिन्यै नमः। ॐ श्रीं मायायै नमः। ॐ श्रीं सर्वमायाप्रभञ्जन्यै नमः। ॐ श्रीं माहेन्द्रै नमः। ॐ श्रीं मन्त्रिण्यै नमः। ॐ श्रीं सिंहे नमः। ॐ ह्रीं इन्द्रजालस्वरूपिण्यै नमः। ॐ श्रीं अवस्थात्रयनिर्मुक्तायै नमः। ॐ श्रीं गुणत्रयविवर्जितायै नमः। ॐ श्रीं ईषणत्रयनिर्मुक्तायै नमः। ॐ श्रीं सर्वरोगविवर्जितायै नमः। ॐ श्रीं योगिध्यानान्तगम्यायै नमः। ॐ श्रीं योगध्यानपरायणायै नमः। ॐ श्रीं त्रयीशिखायै नमः। ॐ श्रीं विशेषज्ञायै नमः। ॐ श्रीं वेदान्तज्ञानरूपिण्यै नमः। ॐ श्रीं भारत्यै नमः। ॐ श्रीं कमलायै नमः। ॐ श्रीं भाषायै नमः। ॐ श्रीं पद्मायै नमः। ॐ श्रीं पद्मवत्यै नमः। ॐ श्रीं कृतये नमः। ॐ श्रीं गौतम्यै नमः। ॐ श्रीं गोमत्यै नमः। ॐ श्रीं गौर्यै नमः। ॐ श्रीं ईशानायै नमः। ॐ श्रीं हंसवाहिन्यै नमः। ॐ श्रीं नारायण्यै नमः। ॐ श्रीं प्रभाधारायै नमः। ॐ श्रीं जाह्नव्यै नमः। ॐ श्रीं शङ्करात्मजायै नमः। ॐ श्रीं चित्रघण्टायै नमः। ॐ श्रीं सुनन्दायै नमः। ॐ श्रीं श्रियै नमः। ॐ श्रीं मानव्यै नमः। ॐ श्रीं मनुसम्भवायै नमः। ॐ श्रीं स्तम्भिन्यै नमः। ॐ श्रीं क्षोभिण्यै नमः। ॐ श्रीं मार्यै नमः। ॐ श्रीं भ्रामिण्यै नमः। ॐ श्रीं शत्रुमारिण्यै नमः। ॐ श्रीं मोहिन्यै नमः। ॐ श्रीं द्वेषिण्यै नमः। ॐ श्रीं वीरायै नमः। ॐ श्रीं अघोरायै नमः। ॐ श्रीं रुद्ररूपिण्यै नमः। ॐ श्रीं रुद्रैकादशिन्यै नमः। ॐ श्रीं पुण्यायै नमः। ॐ श्रीं कल्याण्यै नमः। ॐ श्रीं लाभकारिण्यै नमः। ॐ श्रीं देवदुर्गायै नमः। ॐ श्रीं महादुर्गायै नमः। ॐ श्रीं स्वप्नदुर्गायै नमः। ॐ श्रीं अष्टभैरव्यै नमः। ॐ श्रीं सूर्यचन्द्राग्निरूपायै नमः। ॐ श्रीं ग्रहनक्षत्ररूपिण्यै नमः। ॐ श्रीं बिन्दुनादकलातीतायै नमः। ॐ श्रीं बिन्दुनादकलात्मिकायै नमः। ॐ श्रीं दशवायुजयाकारायै नमः। ॐ श्रीं कलाषोडशसंयुतायै नमः। ॐ श्रीं काश्यप्यै नमः। ॐ श्रीं कमलादेव्यै नमः। ॐ श्रीं नादचक्रनिवासिन्यै नमः। ॐ श्रीं मृडाधारायै नमः। ॐ श्रीं स्थिरायै नमः। ॐ श्रीं गुह्यायै नमः। ॐ श्रीं देविकायै नमः। ॐ श्रीं चक्ररूपिण्यै नमः। ॐ श्रीं अविद्यायै नमः। ॐ श्रीं सार्वर्यै नमः। ॐ श्रीं भुञ्जायै नमः। ॐ श्रीं जम्भासुरनिबर्हिण्यै नमः। ॐ श्रीं श्रीकायायै नमः। ॐ श्रीं श्रीकलायै नमः। ॐ श्रीं शुभ्रायै नमः। ॐ श्रीं कर्मनिर्मूलकारिण्यै नमः। ॐ श्रीं आदिलक्ष्म्यै नमः। ॐ श्रीं गुणाधारायै नमः। ॐ श्रीं पञ्चब्रह्मात्मिकायै नमः। ॐ श्रीं परायै नमः। ॐ श्रीं श्रुतये नमः। ॐ श्रीं ब्रह्ममुखावासायै नमः। ॐ श्रीं सर्वसम्पत्तिरूपिण्यै नमः। ॐ श्रीं मृतसञ्जीवन्यै नमः। ॐ श्रीं मैत्र्यै नमः। ॐ श्रीं कामिन्यै नमः। ॐ श्रीं कामवर्जितायै नमः। ॐ श्रीं निर्वाणमार्गदायै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं हंसिन्यै नमः। ॐ श्रीं कासिकायै नमः। ॐ श्रीं क्षमायै नमः। ॐ श्रीं सपर्यायै नमः। ॐ श्रीं गुणिन्यै नमः। ॐ श्रीं भिन्नायै नमः। ॐ श्रीं निर्गुणायै नमः। ॐ श्रीं खण्डिताशुभायै नमः। ॐ श्रीं स्वामिन्यै नमः। ॐ श्रीं वेदिन्यै नमः। ॐ श्रीं सुख्यायै नमः। ॐ श्रीं शाम्बर्यै नमः। ॐ श्रीं चक्रधारिण्यै नमः। ॐ श्रीं दण्डिन्यै नमः। ॐ श्रीं मुण्डिन्यै नमः। ॐ श्रीं व्याघ्र्यै नमः। ॐ श्रीं शिखिन्यै नमः। ॐ श्रीं सोमहन्तये नमः। ॐ श्रीं चिन्तामणये नमः। ॐ श्रीं चिदानन्दायै नमः। ॐ श्रीं पञ्चबाणप्रबोधिन्यै नमः। ॐ श्रीं बाणस्त्रेणये नमः। ॐ श्रीं सहस्राक्षै नमः। ॐ श्रीं सहस्रभुजपादुकायै नमः। ॐ श्रीं सन्ध्याबलये नमः। ॐ श्रीं त्रिसन्ध्याख्यायै नमः। ॐ श्रीं ब्रह्माण्डमणिभूषणायै नमः। ॐ श्रीं वासव्यै नमः। ॐ श्रीं वारुणीसेनायै नमः। ॐ श्रीं कुलिकायै नमः। ॐ श्रीं मन्त्ररञ्जिन्यै नमः। ॐ श्रीं जितप्राणस्वरूपायै नमः। ॐ श्रीं कान्तायै नमः। ॐ श्रीं काम्यवरप्रदायै नमः। ॐ श्रीं मन्त्रब्राह्मणविद्यार्थायै नमः। ॐ श्रीं नादरूपायै नमः। ॐ श्रीं हविष्मत्यै नमः। ॐ श्रीं अधर्वणिश्रुतये नमः। ॐ श्रीं शून्यायै नमः। ॐ श्रीं कल्पनावर्जितायै नमः। ॐ श्रीं सत्यै नमः। ॐ श्रीं सत्ताजातये नमः। ॐ श्रीं प्रमायै नमः। ॐ श्रीं अमेयायै नमः। ॐ श्रीं अप्रमितये नमः। ॐ श्रीं प्राणदायै नमः। ॐ श्रीं गतये नमः। ॐ श्रीं अपर्णायै नमः। ॐ श्रीं पञ्चवर्णायै नमः। ॐ श्रीं सर्वदायै नमः। ॐ श्रीं भुवनेश्वर्यै नमः। ॐ श्रीं त्रैलोक्यमोहिन्यै नमः। ॐ श्रीं विद्यायै नमः। ॐ श्रीं सर्वभर्त्यै नमः। ॐ श्रीं क्षरायै नमः। ॐ श्रीं अक्षरायै नमः। ॐ श्रीं हिरण्यवर्णायै नमः। ॐ श्रीं हरिण्यै नमः। ॐ श्रीं सर्वोपद्रवनाशिन्यै नमः। ॐ श्रीं कैवल्यपदवीरेखायै नमः। ॐ श्रीं सूर्यमण्डलसंस्थितायै नमः। ॐ श्रीं सोममण्डलमध्यस्थायै नमः। ॐ श्रीं वह्निमण्डलसंस्थितायै नमः। ॐ श्रीं वायुमण्डलमध्यस्थायै नमः। ॐ श्रीं व्योममण्डलसंस्थितायै नमः। ॐ श्रीं चक्रिकायै नमः। ॐ श्रीं चक्रमध्यस्थायै नमः। ॐ श्रीं चक्रमार्गप्रवर्तिन्यै नमः। ॐ श्रीं कोकिलाकुलचक्रेशायै नमः। ॐ श्रीं पक्षतये नमः। ॐ श्रीं पङ्क्तिपावनायै नमः। ॐ श्रीं सर्वसिद्धान्तमार्गस्थायै नमः। ॐ श्रीं षड्वर्णावरवर्जितायै नमः। ॐ श्रीं शतरुद्रहरायै नमः। ॐ श्रीं हन्त्रे नमः। ॐ श्रीं सर्वसंहारकारिण्यै नमः। ॐ श्रीं पुरुषायै नमः। ॐ श्रीं पौरुष्यै नमः। ॐ श्रीं तुष्टये नमः। ॐ श्रीं सर्वतन्त्रप्रसूतिकायै नमः। ॐ श्रीं अर्धनारीश्वर्यै नमः। ॐ श्रीं देव्यै नमः। ॐ श्रीं सर्वविद्याप्रदायिन्यै नमः। ॐ श्रीं भार्गव्यै नमः। ॐ श्रीं याजुषीविद्यायै नमः। ॐ श्रीं भूजुषीविद्यायै नमः। ॐ श्रीं सर्वोपनिषदास्थितायै नमः। ॐ श्रीं व्योमकेशायै नमः। ॐ श्रीं अखिलप्राणायै नमः। ॐ श्रीं पञ्चकोशविलक्षणायै नमः। ॐ श्रीं पञ्चकोशात्मिकायै नमः। ॐ श्रीं प्रतीचे नमः। ॐ श्रीं पञ्चब्रह्मात्मिकायै नमः। ॐ श्रीं शिवायै नमः। ॐ श्रीं जगज्जराजनित्रे नमः। ॐ श्रीं पञ्चकर्मप्रसूतिकायै नमः। ॐ श्रीं वाग्देव्यै नमः। ॐ श्रीं आभरणाकारायै नमः। ॐ श्रीं सर्वकाम्यस्थितास्थितये नमः। ॐ श्रीं अष्टादशचतुष्षष्टिपीठिकाविद्यायुतायै नमः। ॐ श्रीं कालिकाकर्षणश्यामायै नमः। ॐ श्रीं यक्षिण्यै नमः। ॐ श्रीं किन्नरेश्वर्यै नमः। ॐ श्रीं केतक्यै नमः। ॐ श्रीं मल्लिकायै नमः। ॐ श्रीं अशोकायै नमः। ॐ श्रीं वाराह्यै नमः। ॐ श्रीं धरण्यै नमः। ॐ श्रीं ध्रुवायै नमः। ॐ श्रीं नारसिंह्यै नमः। ॐ श्रीं महाग्रास्यायै नमः। ॐ श्रीं भक्तानामार्तिनाशिन्यै नमः। ॐ श्रीं अन्तर्बलायै नमः। ॐ श्रीं स्थिरायै नमः। ॐ श्रीं लक्ष्म्यै नमः। ॐ श्रीं जरामरणनाशिन्यै नमः। ॐ श्रीं श्रीरञ्जितायै नमः। ॐ श्रीं महाकायायै नमः। ॐ श्रीं सोमसूर्याग्निलोचनायै नमः। ॐ श्रीं अदितये नमः। ॐ श्रीं देवमात्रे नमः। ॐ श्रीं अष्टपुत्रायै नमः। ॐ श्रीं अष्टयोगिन्यै नमः। ॐ श्रीं अष्टप्रकृतये नमः। ॐ श्रीं अष्टाष्टविभ्राजद्विकृताकृतये नमः। ॐ श्रीं दुर्भिक्षध्वंसिन्यै नमः। ॐ श्रीं सीतायै नमः। ॐ श्रीं सत्यायै नमः। ॐ श्रीं रुक्मिण्यै नमः। ॐ श्रीं ख्यातिजायै नमः। ॐ श्रीं भार्गव्यै नमः। ॐ श्रीं देवयोनये नमः। ॐ श्रीं तपस्विन्यै नमः। ॐ श्रीं शाकम्भर्यै नमः। ॐ श्रीं महासोणायै नमः। ॐ श्रीं गरुडोपरि संस्थितायै नमः। ॐ श्रीं सिंहगायै नमः। ॐ श्रीं व्याघ्रगायै नमः। ॐ श्रीं वायुगायै नमः। ॐ श्रीं महाद्रिगायै नमः। ॐ श्रीं अकारादिक्षकारान्तायै नमः। ॐ श्रीं सर्वविद्याधिदेवतायै नमः। ॐ श्रीं मन्त्रव्याख्याननिपुणायै नमः। ॐ श्रीं ज्योतिशास्त्रैकलोचनायै नमः। ॐ श्रीं इडापिङ्गलिकामध्यसुषुम्नायै नमः। ॐ श्रीं ग्रन्थिभेदिन्यै नमः। ॐ श्रीं कालचक्राश्रयोपेतायै नमः। ॐ श्रीं कालचक्रस्वरूपिण्यै नमः। ॐ श्रीं वैसारद्यै नमः। ॐ श्रीं मतिश्रेष्ठायै नमः। ॐ श्रीं वरिष्ठायै नमः। ॐ श्रीं सर्वदीपिकायै नमः। ॐ श्रीं वैनायक्यै नमः। ॐ श्रीं वरारोहायै नमः। ॐ श्रीं श्रोणिवेलायै नमः। ॐ श्रीं बहिर्वलये नमः। ॐ श्रीं जम्भिन्यै नमः। ॐ श्रीं जृम्भिण्यै नमः। ॐ श्रीं जम्भकारिण्यै नमः। ॐ श्रीं गणकारिकायै नमः। ॐ श्रीं शरण्यै नमः। ॐ श्रीं चक्रिकायै नमः। ॐ श्रीं अनन्तायै नमः। ॐ श्रीं सर्वव्याधिचिकित्सक्यै नमः। ॐ श्रीं देवक्यै नमः। ॐ श्रीं देवसङ्काशायै नमः। ॐ श्रीं वारिधये नमः। ॐ श्रीं करुणाकरायै नमः। ॐ श्रीं सर्वर्यै नमः। ॐ श्रीं सर्वसम्पन्नायै नमः। ॐ श्रीं सर्वपापप्रभञ्जन्यै नमः। ॐ श्रीं एकमात्रायै नमः। ॐ श्रीं द्विमात्रायै नमः। ॐ श्रीं त्रिमात्रायै नमः। ॐ श्रीं अपरायै नमः। ॐ श्रीं अर्धमात्रायै नमः। ॐ श्रीं परायै नमः। ॐ श्रीं सूक्ष्मायै नमः। ॐ श्रीं सूक्ष्मार्धार्धपरायै नमः। ॐ श्रीं एकवीरायै नमः। ॐ श्रीं विशेषाख्यायै नमः। ॐ श्रीं षष्ठीदेव्यै नमः। ॐ श्रीं मनस्विन्यै नमः। ॐ श्रीं नैष्कर्म्यायै नमः। ॐ श्रीं निष्कलालोकायै नमः। ॐ श्रीं ज्ञानकर्माधिकायै नमः। ॐ श्रीं गुणायै नमः। ॐ श्रीं सम्बन्ध्वानन्दसन्दोहायै नमः। ॐ श्रीं व्योमाकारायै नमः। ॐ श्रीं अनिरूपितायै नमः। ॐ श्रीं गद्यपद्यात्मिकायै नमः। ॐ श्रीं वाण्यै नमः। ॐ श्रीं सर्वालङ्कारसंयुतायै नमः। ॐ श्रीं साधुबन्धपदन्यासायै नमः। ॐ श्रीं सर्वौकसे नमः। ॐ श्रीं घटिकावलये नमः। ॐ श्रीं षट्कर्मिण्यै नमः। ॐ श्रीं कर्कशाकारायै नमः। ॐ श्रीं सर्वकर्मविवर्जितायै नमः। ॐ श्रीं आदित्यवर्णायै नमः। ॐ श्रीं अपर्णायै नमः। ॐ श्रीं कामिन्यै नमः। ॐ श्रीं वररूपिण्यै नमः। ॐ श्रीं ब्रह्माण्यै नमः। ॐ श्रीं ब्रह्मसन्तानायै नमः। ॐ श्रीं वेदवागीश्वर्यै नमः। ॐ श्रीं शिवायै नमः। ॐ श्रीं पुराणन्यायमीमांसाधर्मशास्त्रागमश्रुतायै नमः। ॐ श्रीं सद्यो वेदवत्यै नमः। ॐ श्रीं सर्वायै नमः। ॐ श्रीं हंस्यै नमः। ॐ श्रीं विद्याधिदेवतायै नमः। ॐ श्रीं विश्वेश्वर्यै नमः। ॐ श्रीं जगद्धात्रै नमः। ॐ श्रीं विश्वनिर्माणकारिण्यै नमः। ॐ श्रीं वैदिक्यै नमः। ॐ श्रीं वेदरूपायै नमः। ॐ श्रीं कालिकायै नमः। ॐ श्रीं कालरूपिण्यै नमः। ॐ श्रीं नारायण्यै नमः। ॐ श्रीं महादेव्यै नमः। ॐ श्रीं सर्वतत्त्वप्रवर्तिन्यै नमः। ॐ श्रीं हिरण्यवर्णरूपायै नमः। ॐ श्रीं हिरण्यपदसम्भवायै नमः। ॐ श्रीं कैवल्यपदव्यै नमः। ॐ श्रीं पुण्यायै नमः। ॐ श्रीं कैवल्यज्ञानलक्षितायै नमः। ॐ श्रीं ब्रह्मसम्पत्तिरूपायै नमः। ॐ श्रीं ब्रह्मसम्पत्तिकारिण्यै नमः। ॐ श्रीं वारुण्यै नमः। ॐ श्रीं वारुणाराध्यायै नमः। ॐ श्रीं सर्वकर्मप्रवर्तिन्यै नमः। ॐ श्रीं एकाक्षरपरायै नमः। ॐ श्रीं अयुक्तायै नमः। ॐ श्रीं सर्वदारिद्र्यभञ्जिन्यै नमः। ॐ श्रीं पाशाङ्कुशान्वितायै नमः। ॐ श्रीं दिव्यायै नमः। ॐ श्रीं वीणाव्याख्याक्षसूत्रभृते नमः। ॐ श्रीं एकमूर्त्यै नमः। ॐ श्रीं त्रयीमूर्त्यै नमः। ॐ श्रीं मधुकैटभभञ्जिन्यै नमः। ॐ श्रीं साङ्ख्यायै नमः। ॐ श्रीं साङ्ख्यवत्यै नमः। ॐ श्रीं ज्वालायै नमः। ॐ श्रीं ज्वलन्त्यै नमः। ॐ श्रीं कामरूपिण्यै नमः। ॐ श्रीं जाग्रत्यै नमः। ॐ श्रीं सर्वसम्पत्तये नमः। ॐ श्रीं सुषुप्तायै नमः। ॐ श्रीं श्रेष्ठदायिन्यै नमः। ॐ श्रीं कपालिन्यै नमः। ॐ श्रीं महादंष्ट्रायै नमः। ॐ श्रीं भ्रुकुटीकुटिलासनायै नमः। ॐ श्रीं सर्वावासायै नमः। ॐ श्रीं सुवासायै नमः। ॐ श्रीं बृहत्यै नमः। ॐ श्रीं अष्टयै नमः। ॐ श्रीं शक्वर्यै नमः। ॐ श्रीं छन्दोगणप्रतिष्ठायै नमः। ॐ श्रीं कल्माष्यै नमः। ॐ श्रीं करुणात्मिकायै नमः। ॐ श्रीं चक्षुष्मत्यै नमः। ॐ श्रीं महाघोषायै नमः। ॐ श्रीं खड्गचर्मधरायै नमः। ॐ श्रीं असनये नमः। ॐ श्रीं शिल्पवैचित्रविद्योतायै नमः। ॐ श्रीं सर्वतोभद्रवासिन्यै नमः। ॐ श्रीं अचिन्त्यलक्षणाकारायै नमः। ॐ श्रीं सूत्रभाष्यनिबन्धनायै नमः। ॐ श्रीं सर्वसेवार्धसम्पत्तये नमः। ॐ श्रीं सर्वशास्त्रार्धमातृकायै नमः। ॐ श्रीं अकारादिक्षकारान्त सर्ववर्णकृतस्थलायै नमः। ॐ श्रीं सर्वलक्ष्म्यै नमः। ॐ श्रीं सदानन्दायै नमः। ॐ श्रीं सारविद्यायै नमः। ॐ श्रीं सदाशिवायै नमः। ॐ श्रीं सर्वज्ञायै नमः। ॐ श्रीं सर्वशक्त्यै नमः। ॐ श्रीं खेचरीरूपगायै नमः। ॐ श्रीं उच्छ्रितायै नमः। ॐ श्रीं अणिमादिगुणोपेतायै नमः। ॐ श्रीं पराकाष्ठायै नमः। ॐ श्रीं परागतये नमः। ॐ श्रीं हंसयुक्तविमानस्थायै नमः। ॐ श्रीं हंसारूढायै नमः। ॐ श्रीं शशिप्रभायै नमः। ॐ श्रीं भवान्यै नमः। ॐ श्रीं वासनाशक्त्यै नमः। ॐ श्रीं आकृतिस्थाखिलायै नमः। ॐ श्रीं अखिलायै नमः। ॐ श्रीं तन्त्रहेतवे नमः। ॐ श्रीं विचित्राङ्ग्यै नमः। ॐ श्रीं व्योमगङ्गाविनोदिन्यै नमः। ॐ श्रीं वर्षायै नमः। ॐ श्रीं वार्षिकायै नमः। ॐ श्रीं ऋग्यजुस्सामरूपिण्यै नमः। ॐ श्रीं महानद्यै नमः। ॐ श्रीं नदीपुण्यायै नमः। ॐ श्रीं अगण्यपुण्यगुणक्रियायै नमः। ॐ श्रीं समाधिगतलभ्यार्थायै नमः। ॐ श्रीं श्रोतव्यायै नमः। ॐ श्रीं स्वप्रियायै नमः। ॐ श्रीं घृणायै नमः। ॐ श्रीं नामाक्षरपरायै नमः। ॐ श्रीं उपसर्गनखाञ्चितायै नमः। ॐ श्रीं निपातोरुद्वयी जङ्घायै नमः। ॐ श्रीं मातृकायै नमः। ॐ श्रीं मन्त्ररूपिण्यै नमः। ॐ श्रीं आसीनायै नमः। ॐ श्रीं शयनायै नमः। ॐ श्रीं तिष्ठन्त्यै नमः। ॐ श्रीं धावनाधिकायै नमः। ॐ श्रीं लक्षलक्षणयोगाध्यायै नमः। ॐ श्रीं ताद्रूप्यगणनाकृतयै नमः। ॐ श्रीं एकरूपायै नमः। ॐ श्रीं नैकरूपायै नमः। ॐ श्रीं तस्यै नमः। ॐ श्रीं इन्दुरूपायै नमः। ॐ श्रीं तदाकृतये नमः। ॐ श्रीं समासतद्धिताकारायै नमः। ॐ श्रीं विभक्तिवचनात्मिकायै नमः। ॐ श्रीं स्वाहाकारायै नमः। ॐ श्रीं स्वधाकारायै नमः। ॐ श्रीं पत्यङ्गार्थनन्दिन्यै नमः। ॐ श्रीं गम्भीरायै नमः। ॐ श्रीं गहनायै नमः। ॐ श्रीं गुह्यायै नमः। ॐ श्रीं योनिलिङ्गार्धधारिण्यै नमः। ॐ श्रीं शेषवासुकी संसेव्यायै नमः। ॐ श्रीं चपलायै नमः। ॐ श्रीं वरवर्णिन्यै नमः। ॐ श्रीं कारुण्याकारसम्पत्तये नमः। ॐ श्रीं कीलकृते नमः। ॐ श्रीं मन्त्रकीलिकायै नमः। ॐ श्रीं शक्तिबीजात्मिकायै नमः। ॐ श्रीं सर्वमन्त्रेष्ठायै नमः। ॐ श्रीं अक्षयकामनायै नमः। ॐ श्रीं आग्नेयै नमः। ॐ श्रीं पार्थिवायै नमः। ॐ श्रीं आप्यायै नमः। ॐ श्रीं वायव्यायै नमः। ॐ श्रीं व्योमकेतनायै नमः। ॐ श्रीं सत्यज्ञानात्मिकानन्दायै नमः। ॐ श्रीं ब्राह्म्यै नमः। ॐ श्रीं ब्रह्मणे नमः। ॐ श्रीं सनातन्यै नमः। ॐ श्रीं अविद्यावासनायै नमः। ॐ श्रीं मायाप्रकृतये नमः। ॐ श्रीं सर्वमोहिन्यै नमः। ॐ श्रीं शक्तये नमः। ॐ श्रीं धारणशक्तये नमः। ॐ श्रीं चिदचिच्चक्तियोगिन्यै नमः। ॐ श्रीं वक्त्रारुणायै नमः। ॐ श्रीं महामायायै नमः। ॐ श्रीं मरीचये नमः। ॐ श्रीं मदमर्दिन्यै नमः। ॐ श्रीं विराजे नमः। ॐ श्रीं स्वाहायै नमः। ॐ श्रीं स्वधायै नमः। ॐ श्रीं शुद्धायै नमः। ॐ श्रीं निरूपास्तये नमः। ॐ श्रीं सुभक्तिगायै नमः। ॐ श्रीं निरूपिताद्वयी विद्यायै नमः। ॐ श्रीं नित्यानित्यस्वरूपिण्यै नमः। ॐ श्रीं वैराजमार्गसञ्चारायै नमः। ॐ श्रीं सर्वसत्पददर्शिन्यै नमः। ॐ श्रीं जालन्धर्यै नमः। ॐ श्रीं मृणान्यै नमः। ॐ श्रीं भवान्यै नमः। ॐ श्रीं भवभञ्जिन्यै नमः। ॐ श्रीं त्रैकालिकज्ञानतन्तवे नमः। ॐ श्रीं त्रिकालज्ञानदायिन्यै नमः। ॐ श्रीं नादातीतायै नमः। ॐ श्रीं स्मृतये नमः। ॐ श्रीं प्रज्ञायै नमः। ॐ श्रीं धात्रीरूपायै नमः। ॐ श्रीं त्रिपुष्करायै नमः। ॐ श्रीं पराजितायै नमः। ॐ श्रीं विधानज्ञायै नमः। ॐ श्रीं विशेषितगुणात्मिकायै नमः। ॐ श्रीं हिरण्यकेशिन्यै नमः। ॐ श्रीं हेमब्रह्मसूत्रविचक्षणायै नमः। ॐ श्रीं असङ्ख्येयपरार्धान्तस्वरव्यञ्जनवैखर्यै नमः। ॐ श्रीं मधुजिह्वायै नमः। ॐ श्रीं मधुमत्यै नमः। ॐ श्रीं मधुमासोदयायै नमः। ॐ श्रीं मधवे नमः। ॐ श्रीं माधव्यै नमः। ॐ श्रीं महाभागायै नमः। ॐ श्रीं मेघगम्भीरनिस्वनायै नमः। ॐ श्रीं ब्रह्मविष्णुमहेशादिज्ञातव्यार्थविशेषगायै नमः। ॐ श्रीं नाभौ वह्निशिखाकारायै नमः। ॐ श्रीं ललाटे चन्द्रसन्निभायै नमः। ॐ श्रीं भ्रूमध्ये भास्कराकारायै नमः। ॐ श्रीं हृदि सर्वताराकृतये नमः। ॐ श्रीं कृत्तिकादिभरण्यन्त नक्षत्रेश्चार्चितोदकायै नमः। ॐ श्रीं ग्रहविद्यात्मिकायै नमः। ॐ श्रीं ज्योतिषे नमः। ॐ श्रीं ज्योतिर्विदे नमः। ॐ श्रीं मतिजीविकायै नमः। ॐ श्रीं ब्रह्माण्डगर्भिण्यै नमः। ॐ श्रीं बालायै नमः। ॐ श्रीं सप्तावरणदेवतायै नमः। ॐ श्रीं वैराजोत्तमसाम्राज्यायै नमः। ॐ श्रीं कुमारकुशलोदयायै नमः। ॐ श्रीं बगलायै नमः। ॐ श्रीं भ्रमराम्बायै नमः। ॐ श्रीं शिवदूत्यै नमः। ॐ श्रीं शिवात्मिकायै नमः। ॐ श्रीं मेरुविन्ध्यातिसंस्थानायै नमः। ॐ श्रीं काश्मीरपुरवासिन्यै नमः। ॐ श्रीं योगनिद्रायै नमः। ॐ श्रीं महानिद्रायै नमः। ॐ श्रीं विनिद्रायै नमः। ॐ श्रीं राक्षसाश्रितायै नमः। ॐ श्रीं सुवर्णदायै नमः। ॐ श्रीं महागङ्गायै नमः। ॐ श्रीं पञ्चाख्यायै नमः। ॐ श्रीं पञ्चसंहतये नमः। ॐ श्रीं सुप्रजातायै नमः। ॐ श्रीं सुवीरायै नमः। ॐ श्रीं सुपोषायै नमः। ॐ श्रीं सुपतये नमः। ॐ श्रीं शिवायै नमः। ॐ श्रीं सुगृहायै नमः। ॐ श्रीं रक्तबीजान्तायै नमः। ॐ श्रीं हतकन्दर्पजीविकायै नमः। ॐ श्रीं समुद्रव्योममध्यस्थायै नमः। ॐ श्रीं समबिन्दुसमाश्रयायै नमः। ॐ श्रीं सौभाग्यरसजीवातवे नमः। ॐ श्रीं सारसारविवेकदृशे नमः। ॐ श्रीं त्रिवल्यादिसुपुष्टाङ्गायै नमः। ॐ श्रीं भारत्यै नमः। ॐ श्रीं भरताश्रितायै नमः। ॐ श्रीं नादब्रह्ममयी विद्यायै नमः। ॐ श्रीं ज्ञानब्रह्ममयी परायै नमः। ॐ श्रीं ब्रह्मनाड्यै नमः। ॐ श्रीं निरुक्तये नमः। ॐ श्रीं ब्रह्मकैवल्यसाधनायै नमः। ॐ श्रीं कालिकेयमहोदारवीर्यविक्रमरूपिण्यै नमः। ॐ श्रीं वडवाग्निशिखावक्त्रायै नमः। ॐ श्रीं महाकवलतर्पणायै नमः। ॐ श्रीं महाभूतायै नमः। ॐ श्रीं महादर्पायै नमः। ॐ श्रीं महासारायै नमः। ॐ श्रीं महाक्रतवे नमः। ॐ श्रीं पञ्चभूतमहाग्रासायै नमः। ॐ श्रीं पञ्चभूतादिदेवतायै नमः। ॐ श्रीं सर्वप्रमाणायै नमः। ॐ श्रीं सम्पत्तये नमः। ॐ श्रीं सर्वरोगप्रतिक्रियायै नमः। ॐ श्रीं ब्रह्माण्डान्तर्बहिर्व्याप्तायै नमः। ॐ श्रीं विष्णुवक्षोविभूषिण्यै नमः। ॐ श्रीं शाङ्कर्यै नमः। ॐ श्रीं निधिवक्त्रस्थायै नमः। ॐ श्रीं प्रवरायै नमः। ॐ श्रीं वरहेतुक्यै नमः। ॐ श्रीं हेममालायै नमः। ॐ श्रीं शिखामालायै नमः। ॐ श्रीं त्रिशिखायै नमः। ॐ श्रीं पञ्चलोचनायै नमः। ॐ श्रीं सर्वागमसदाचारमर्यादायै नमः। ॐ श्रीं यातुभञ्जिन्यै नमः। ॐ श्रीं पुण्यश्लोकप्रबन्धाढ्यायै नमः। ॐ श्रीं सर्वान्तर्यामिरूपिण्यै नमः। ॐ श्रीं सामगानसमाराध्यायै नमः। ॐ श्रीं स्रोतकर्णरसायनायै नमः। ॐ श्रीं जीवलोकैकजीवातवे नमः। ॐ श्रीं भद्रोदारविलोकनायै नमः। ॐ श्रीं तडित्कोटिलसत्कान्त्यै नमः। ॐ श्रीं तरुण्यै नमः। ॐ श्रीं हरिसुन्दर्यै नमः। ॐ श्रीं मेननेत्रायै नमः। ॐ श्रीं इन्द्राक्षै नमः। ॐ श्रीं विशालाक्षै नमः। ॐ श्रीं सुमङ्गलायै नमः। ॐ श्रीं सर्वमङ्गलसम्पन्नायै नमः। ॐ श्रीं साक्षान्मङ्गलदेवतायै नमः। ॐ श्रीं देहहृद्दीपिकायै नमः। ॐ श्रीं दीप्तये नमः। ॐ श्रीं जिह्वपापप्रणाशिन्यै नमः। ॐ श्रीं अर्धचन्द्रोल्लसद्दंष्ट्रायै नमः। ॐ श्रीं यज्ञवाटीविलासिन्यै नमः। ॐ श्रीं महादुर्गायै नमः। ॐ श्रीं महोत्साहायै नमः। ॐ श्रीं महादेवबलोदयायै नमः। ॐ श्रीं डाकिनीड्यायै नमः। ॐ श्रीं शाकिनीड्यायै नमः। ॐ श्रीं साकिनीड्यायै नमः। ॐ श्रीं समस्तजुषे नमः। ॐ श्रीं निरङ्कुशायै नमः। ॐ श्रीं नाकिवन्द्यायै नमः। ॐ श्रीं षडाधाराधिदेवतायै नमः। ॐ श्रीं भुवनज्ञाननिःश्रेणये नमः। ॐ श्रीं भुवनाकारवल्लर्यै नमः। ॐ श्रीं शाश्वत्यै नमः। ॐ श्रीं शाश्वताकारायै नमः। ॐ श्रीं लोकानुग्रहकारिण्यै नमः। ॐ श्रीं सारस्यै नमः। ॐ श्रीं मानस्यै नमः। ॐ श्रीं हंस्यै नमः। ॐ श्रीं हंसलोकप्रदायिन्यै नमः। ॐ श्रीं चिन्मुद्रालङ्कृतकरायै नमः। ॐ श्रीं कोटिसूर्यसमप्रभायै नमः। ॐ श्रीं सुखप्राणिशिरोरेखायै नमः। ॐ श्रीं सददृष्टप्रदायिन्यै नमः। ॐ श्रीं सर्वसाङ्कर्यदोषघ्न्यै नमः। ॐ श्रीं ग्रहोपद्रवनाशिन्यै नमः। ॐ श्रीं क्षुद्रजन्तुभयज्ञै नमः। ॐ श्रीं विषरोगादिभञ्जन्यै नमः। ॐ श्रीं सदा शान्तायै नमः। ॐ श्रीं सदा शुद्धायै नमः। ॐ श्रीं गृहच्छिद्रनिवारिण्यै नमः। ॐ श्रीं कलिदोषप्रशमन्यै नमः। ॐ श्रीं कोलाहलपुरस्थितायै नमः। ॐ श्रीं गौर्यै नमः। ॐ श्रीं लाक्षणिक्यै नमः। ॐ श्रीं मुख्यायै नमः। ॐ श्रीं जगन्याकृतिवर्जितायै नमः। ॐ श्रीं मायायै नमः। ॐ श्रीं विद्यायै नमः। ॐ श्रीं मूलभूतायै नमः। ॐ श्रीं वासव्यै नमः। ॐ श्रीं विष्णुचेतनायै नमः। ॐ श्रीं वादिन्यै नमः। ॐ श्रीं वसुरूपायै नमः। ॐ श्रीं वसुरत्नपरिच्छदायै नमः। ॐ श्रीं छान्दस्यै नमः। ॐ श्रीं चन्द्रहृदयायै नमः। ॐ श्रीं मन्त्रस्वच्छन्दभैरव्यै नमः। ॐ श्रीं वनमालायै नमः। ॐ श्रीं वैजयन्त्यै नमः। ॐ श्रीं पञ्चदिव्यायुधात्मिकायै नमः। ॐ श्रीं पीताम्बरमय्यै नमः। ॐ श्रीं चञ्चत्कौस्तुभायै नमः। ॐ श्रीं हरिकामिन्यै नमः। ॐ श्रीं नित्यायै नमः। ॐ श्रीं तथ्यायै नमः। ॐ श्रीं रमायै नमः। ॐ श्रीं रामायै नमः। ॐ श्रीं रमण्यै नमः। ॐ श्रीं मृत्युभञ्जन्यै नमः। ॐ श्रीं ज्येष्ठायै नमः। ॐ श्रीं काष्ठायै नमः। ॐ श्रीं धनिष्ठान्तायै नमः। ॐ श्रीं शराङ्ग्यै नमः। ॐ श्रीं निर्गुणप्रियायै नमः। ॐ श्रीं मैत्रेयायै नमः। ॐ श्रीं मित्रविन्दायै नमः। ॐ श्रीं शेषशेषकलशयायै नमः। ॐ श्रीं वाराणसीवासलभ्यायै नमः। ॐ श्रीं आर्यावर्तजनस्तुतायै नमः। ॐ श्रीं जगदुत्पत्तिसंस्थानसंहारत्रयकारणायै नमः। ॐ श्रीं तुभ्यं नमः। ॐ श्रीं अम्बायै नमः। ॐ श्रीं विष्णुसर्वस्वायै नमः। ॐ श्रीं महेश्वर्यै नमः। ॐ श्रीं सर्वलोकानां जनन्यै नमः। ॐ श्रीं पुण्यमूर्तये नमः। ॐ श्रीं सिद्धलक्ष्म्यै नमः। ॐ श्रीं महाकाल्यै नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं सद्योजातादिपञ्चाग्निरूपायै नमः। ॐ श्रीं पञ्चकपञ्चकायै नमः। ॐ श्रीं यन्त्रलक्ष्म्यै नमः। ॐ श्रीं भवत्यै नमः। ॐ श्रीं आदये नमः। ॐ श्रीं आद्याद्यायै नमः। ॐ श्रीं सृष्ट्यादिकारणाकारविततये नमः। ॐ श्रीं दोषवर्जितायै नमः। ॐ श्रीं जगल्लक्ष्म्यै नमः। ॐ श्रीं जगन्मात्रे नमः। ॐ श्रीं विष्णुपत्न्यै नमः। ॐ श्रीं नवकोटिमहाशक्तिसमुपास्य पदाम्बुजायै नमः। ॐ श्रीं कनत्सौवर्णरत्नाढ्य सर्वाभरणभूषितायै नमः। ॐ श्रीं अनन्तानित्यमहिष्यै नमः। ॐ श्रीं प्रपञ्चेश्वर्यनायक्यै नमः। ॐ श्रीं अत्युच्छ्रितपदान्तस्थायै नमः। ॐ श्रीं परमव्योमनायक्यै नमः। ॐ श्रीं नाकपृष्ठगताराध्यायै नमः। ॐ श्रीं विष्णुलोकविलासिन्यै नमः। ॐ श्रीं वैकुण्ठराजमहिष्यै नमः। ॐ श्रीं श्रीरङ्गनगराश्रितायै नमः। ॐ श्रीं रङ्गनायक्यै नमः। ॐ श्रीं भूपुत्र्यै नमः। ॐ श्रीं कृष्णायै नमः। ॐ श्रीं वरदवल्लभायै नमः। ॐ श्रीं कोटिब्रह्मादिसंसेव्यायै नमः। ॐ श्रीं कोटिरुद्रादिकीर्तितायै नमः। ॐ श्रीं मातुलुङ्गमयं खेटं बिभ्रत्यै नमः। ॐ श्रीं सौवर्णचषकं बिभ्रत्यै नमः। ॐ श्रीं पद्मद्वयं दधानायै नमः। ॐ श्रीं पूर्णकुम्भं बिभ्रत्यै नमः। ॐ श्रीं कीरं दधानायै नमः। ॐ श्रीं वरदाभये ददानायै नमः। ॐ श्रीं पाशं बिभ्रत्यै नमः। ॐ श्रीं अङ्कुशं बिभ्रत्यै नमः। ॐ श्रीं शङ्खं वहन्त्यै नमः। ॐ श्रीं चक्रं वहन्त्यै नमः। ॐ श्रीं शूलं वहन्त्यै नमः। ॐ श्रीं कृपाणिकां वहन्त्यै नमः। ॐ श्रीं धनुर्बाणौ बिभ्रत्यै नमः। ॐ श्रीं अक्षमालां दधानायै नमः। ॐ श्रीं चिन्मुद्रां बिभ्रत्यै नमः। ॐ श्रीं अष्टादशभुजायै नमः। ॐ श्रीं लक्ष्मी नमः। ॐ श्रीं महाष्टादशपीठगायै नमः। ॐ श्रीं भूमिनीलादिसंसेव्यायै नमः। ॐ श्रीं स्वामिचित्तानुवर्तिन्यै नमः। ॐ श्रीं पद्मायै नमः। ॐ श्रीं पद्मालयायै नमः। ॐ श्रीं पद्मिन्यै नमः। ॐ श्रीं पूर्णकुम्भाभिषेचितायै नमः। ॐ श्रीं इन्दिरायै नमः। ॐ श्रीं इन्दिराभाक्ष्यै नमः। ॐ श्रीं क्षीरसागरकन्यकायै नमः। ॐ श्रीं भार्गव्यै नमः। ॐ श्रीं स्वतस्त्रेच्छायै नमः। ॐ श्रीं वशीकृतजगत्पतये नमः। ॐ श्रीं मङ्गलानां मङ्गलाय नमः। ॐ श्री देवतानां देवतायै नमः। ॐ श्रीं उत्तमानामुत्तमायै नमः। ॐ श्रीं श्रेयसे नमः। ॐ श्रीं परमामृतायै नमः। ॐ श्रीं धनधान्याभिवृद्धये नमः। ॐ श्रीं सार्वभौमसुखोच्छ्रयायै नमः। ॐ श्रीं आन्दोलिकादिसौभाग्यायै नमः। ॐ श्रीं मत्तेभादिमहोदयायै नमः। ॐ श्रीं पुत्रपौत्राभिवृद्धये नमः। ॐ श्रीं विद्याभोगवलादिकायै नमः। ॐ श्रीं आयुरारोग्यसम्पत्तये नमः। ॐ श्रीं अष्टैश्वर्यायै नमः। ॐ श्रीं परमेशविभूतये नमः। ॐ श्रीं सूक्ष्मात् सूक्ष्मतरागतये नमः। ॐ श्रीं सदयापाङ्गसन्दत्त ब्रह्मेन्द्रादिपदस्थितये नमः। ॐ श्रीं अव्याहतमहाभाग्यायै नमः। ॐ श्रीं अक्षोभ्यविक्रमायै नमः। ॐ श्रीं वेदानां समन्वयायै नमः। ॐ श्रीं वेदानामविरोधायै नमः। ॐ श्रीं निःश्रेयसपदप्राप्तिसाधनायै नमः। ॐ श्रीं निःश्रेयसपदप्राप्तिफलायै नमः। ॐ श्रीं श्रीमन्तराजराज्ञै नमः। ॐ श्रीं श्रीविद्यायै नमः। ॐ श्रीं क्षेमकारिण्यै नमः। ॐ श्रीं बीजजपसन्तुष्टायै नमः। ॐ श्रीं श्रीं बीजजपसन्तुष्टायै नमः। ॐ श्रीं ऐं ह्रीं श्रीं बीजपालिकायै नमः। ॐ श्रीं प्रपत्तिमार्गसुलभायै नमः। ॐ श्रीं विष्णुप्रथमकिङ्कर्यै नमः। ॐ श्रीं क्लीङ्कारार्थसावित्र्यै नमः। ॐ श्रीं सौमङ्गल्याधिदेवतायै नमः। ॐ श्रीं श्रीषोडशाक्षरी विद्यायै नमः। ॐ श्रीं श्रीयन्त्रपुरवासिन्यै नमः। ॐ श्रीं सर्वमङ्गलमाङ्गल्यायै नमः। ॐ श्रीं शिवायै नमः। ॐ श्रीं सर्वार्थसाधिकायै नमः। ॐ श्रीं शरण्यायै नमः। ॐ श्रीं त्र्यम्बकायै नमः। ॐ श्रीं गौर्यै नमः। ॐ श्रीं नारायण्यै नमः। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि।